ब्रह्मणाम् ब्रह्मणस्पद आनश्रणवन्नोचभिस्येदसादनम् प्रणादेवी सरस्वदेवाजयभिर्वाजिनीवते धीनामवित्रियवतो गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः श्रीमहागणपतये नमः श्रीमहासरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् ओम् देवीं वाचमजनयन्द्रदेवास्तां विश्वरो वा प्रभवो वदन्ते सारो मन्द्रेषमूर्जं दोहाराधे दुर्वागतुष्ठतेतो अयं मुहूर्तस्त मुहूर्त अस्तो वेदादधे समुत्पन्नाद्वैतामृतपायनम् वन्दे ब्रह्मानन्दतीर्थं देशिकं ब्रह्मरूपिणम् अद्वैतामृतसिंहौ मग्नं भवसंमज्जनोद्धरणं वेदप्रोक्तसुधर्मानखिलान् कृत्वा तीर्णं भवसिन्धुं सर्वाञ्छिष्यान् सततं वचनैः संसेचन्तं मृदुमधुरैः ब्रह्मानन्दसुतीर्थं गल मनसा वाचा गुरुवर्यम् कृत्वा सर्वे सततं सिद्धिं वै प्राप्ता कुशलं शुद्धे चित्ते ध्यायत शङ्कर शुभरूपम् एवं चरिते सिद्धे हस्ते भवतीत्येवं भाषन्तम् ब्रह्मानन्दसुतीर्थं गलये मनसा वाचा गुरुवर्यम् वेदाः सर्वे जीव ब्रह्म भेदं सम्यक् कथयन्ति ब्रह्माचारं नान्यो मत्वा बोधः सर्वं गुरुवर्या प्रादुर्ज्ञानं बोधितवन्तं स्वात्मा भिन्नं गुरुदेवम् ब्रह्मानन्दसुतीर्थं गलये मनसा वाचा गुरुवर्यम् मायारचितं सकलं दृश्यं द्वैतं तस्मादुःखं वै मायामोहनिरासाद्वैतं नश्यतेत सत्यमिति मायामोहनिवारणनिपुणं मायाशान्त्ये गुरुदेवम् ब्रह्मानन्दसुतीर्थं कलये मनसा वाचा गुरुवर्यम् मन्दस्मितमृदुभाषणशीलं मन्दोद्धरणे कटिबद्धम् मायातीतमनादिं सततं चिन्मयरूपं चिन्मानम् मातुः कृपया सकला विद्या सम्प्राप्तः सन् विहरन्तम् ब्रह्मानन्दसुतीर्थं कलये मनसा वाचा गुरुवर्यम् ब्रह्मानन्दसुतीर्थं कलये मनसा वाचा गुरुवर्यम् मनसा वाचा गुरुवर्यम् मनसा वाचा गुरुवर्यम् ब्रह्माण्डतीर्थस्वामि भगवान्निति ॐ न कर्मणा न प्रजया धनेन त्यागेणैक अमृतत्वपादशोः परेडराकं हितं गुहायां विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगाद्यतय श्रद्ध ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे दह्रं विपाप्मं वरवे ऐष्मभूतं यत्पुण्डरीकं पुरपद्यतग्रस्तम् तत्रापि दह्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासिव्यं यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वर
शंकरं शंकराचार्यं केशवं बादरायणं सूत्र भाष्य कृतौ वन्दे भगवन्तौ पुनः पुनः श्रुतिस्मृति पुराणानां आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरं मच्चित्तं पंगीरुहम भोज्यया किंकरीयस्य सामाया शंकराचार्य बास्त्रये नमः पार्वती पदे हर हर महादेव। ओम आदर दारुते समस्रिजो विखानि त्वामरणावान् भद्वधानां महान्तामि द्रपर्वतं वियाद्वः श्रीजाद्धाराः आवायद्दान् दारुत्सामश्रीजाः विखानि त्वमर्णवान् बद्वधानां आराम्णाः महान्तमिन्द्रपर्वतं विया आद्वाः श्रीजाद्धारा आहा आवायद्दान वाया ओहो वाहान आवो राजा नामध्वा रस्या रुद्रां हो ताराम सात्ययजां रोदासेयो हो अग्निं पुरा तनाये नोरा चित्तात हिरण्या रो पामवा साये कारणो धाम ओम ओम ध्रुवन्ते राजा वरुण ध्रुवं देवा बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् अयं मुहूर्तस्य मुहूर्तोऽस्तो मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणां आनुकूल्य फलसिद्धिरस्तो यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जय मङ्गलम् वागीशाद्या सुमनसः सर्वार्थानापक्रमे यन्नत्वा कृतकृत्याश्चेस्तन्नमामि गजाननम् अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तेकदाधारः मूर्तये ब्रह्मणे नमः।
शुक्लां वरधरं विष्टं शशवर्णं चतुर्भुजं विखण्डवदनं ध्यायेत् सर्वविघ्नोपशान्तयेत् अभीप्सितार्थसिद्ध्यर्थं बोधितो यशस्वे सर्वविघ्नार्थे तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके हिरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते तस्मै नारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः शशिपुरन्दराभ्यां नमः अरुन्धते वसिष्ठाभ्यां नमः श्री सीताराभ्यां नमः माता पितृभ्यां नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः वास्तुदेवताभ्यो नमः एतत्कर्माङ्गप्रधानदेवताभ्यो नमः आदित्यादिनवग्रहेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः ोपवाम्यहम् केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्करणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तु भूतपिशाचाः एते भूमिकारकाः ब्रह्मकर्म समारभे प्रणवस्य परब्रह्मरुचिः परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे विनियोगः ब्रह्मभूर्भुवस्वरोम् मम उपात्त समस्त दुर्दक्षे द्वारा श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीत्यर्थम् शुभे शोभने मुहूर्ते श्री महाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वै वस्तुतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमपादे विक्रमशके बौद्धावतारे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणभागे विन्ध्यस्योत्तर आर्यावर्त्यैकदेशे असीवर्णयोर्मध्ये अविमुक्तवाराणसीक्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टकविराजिते उत्तरवाहिन्याः भागीरथ्याः पश्चिमे तीरे ब्रह्मणाले महामणिकर्णिकाक्षेत्रे श्रीविश्वेश्वरादि त्रयस्त्रिंशत्कोटिदेवता गोब्राह्मणहरिहरगुरुचरणसन्निधो अस्मिन् वर्तमानव्यावहारिक चान्द्रमानेन स्वस्ति श्री शोभगृह्णावसंवत्सरे उदगयने वसन्तर्तो वैशाखमासे शुक्लपक्षे द्वादश्यां भौमवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवङ्गण विशेषण विशिष्टायां शुभतिथो श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थो ॐ अस्य श्री धर्मग्लान्यधर्माभ्युत्थान निर्वृत्तिपूर्वक धर्म संस्थापन द्वारा प्राणिसद्भाव विश्वकल्याण सिद्ध्यर्थम् अस्य श्री भगवतो देवदेवस्य देवता सार्वभौमस्य अन्नपूर्णा विशालाक्षी जाने श्री काशी विश्वनाथस्य परिपूर्णानुग्रहोपलब्धये सकल देवता वंद्यस्य प्रथम पूजनीयस्य डुंडिगणपते परिपूर्णानुग्रहकटाक्ष सिद्ध्यर्थम् क्षेत्रपालक कालभैरव दंडपाण्योः परिपूर्णानुग्रहोपलब्धेः भागीरथ्याः गङ्गामातुः निरन्तरं प्रवहन्त्याः ज्ञानदायिन्याः विमलमतिदायाश्च परिपूर्णानुग्रहप्राप्त्यर्थं यस्य कण्ठे सदा काशीति वर्णद्वयात्मकः मन्त्रः मन्त्रस्तिष्ठति स एव कुशली स एव कुशली काशीवर्णद्वयात्मकसुधां यः पिबति सः नैर्जरीं दशां हित्वा सुधैः सुधैव जायते काशीत्यक्षरद्वय श्रवणेनैव पुनर्गर्भज कथानेव न शृणोति गच्छता तिष्ठता स्वपता जागृता वापि काशीति एष एव महामन्त्रो
येन जप्यते स एव निर्भयः काशीं त्यक्त्वा अन्यत्रापि काशी काशीति जपतो मुक्तिः पुरतेव प्रकाशते इत्येवम् अनेक प्रकारेण विशिष्टत्वेन वर्णिते देवी प्रीत्यै विश्वनाथेनैव स्वयं विनिर्मिते आनन्दकाननापरनाम्नि काशीक्षेत्रे अस्मद्गुरुचरणैः ब्रह्मानन्दतीर्थैः संकल्पित निर्मास्यमान काशी ब्रह्मस्वभवने केदारघट्टे काशी गौरी केदारेश्वर सन्निधो अत्यंत पुण्यतमे मेषंगते गुरौ सार्ध त्रिकोटि सार्ध त्रिकोटि सहिता गंगा पुष्कर महापुष्कर काले यत्रैक पुण्यप्लानेन शिवलिंगस्य मूर्धने देश दश सौवर्णिकं पुण्यं कस्तां काशीं प्रत्येत यत्र दंड प्रणामेन अप्येकेन शिवाग्रतः तुच्छमेन्द्रं पदं प्राहो तां काशीं कोऽपि मुञ्चति यत्रैकद्वयमात्रं तु भोजयित्वा यथेच्छया वाजपेयाधिकं पुण्यं तां काशीं कोऽपि मुञ्चति इति प्रमाण वाक्यानुसारेण काशी महाक्षेत्रागन्तॄणां शुचिकर शुभकर अन्नदान वितरण कर्मणि भूरि भूदान कर्मणि च ये प्रत्यक्षं पारोक्षं वा सहायमाचरितवन्तः तेषां सर्वेषां आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विधा फलपुरुषार्थं सर्वेषां दातॄणां शारीरिक मानसिक आर्थिक व्यापार व्यवहार आरोग्य प्रतिबंधक निवृत्ति द्वारा भक्ति ज्ञान वैराग्य सिद्ध्यर्थं धर्मार्थ कामोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं श्री काशी गंगा विश्वनाथानुग्रह प्रसाद प्राप्तये यथाशक्ति गणेश रुद्राभिषेचनानि यथाशक्ति अन्नप्रसाद वितरणानि च यथाशक्ति करिष्ये आदौ निर्विघ्नेन परिसमाप्त्यर्थं महागणाधिपति पूजन प्रार्थनञ्च करिष्ये तदंगा कलशाराधनं करिष्ये कलशं गन्धपुष्पाक्षतैरभ्यर्च कलशस्य मुखे विष्टः कंठे रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्फुटाः कुक्षोत्सागरा सर्वे सप्तदीपा वसुन्धरा अत्र गायत्री सावित्री शान्तिः पुष्टिकरे तथा आयान्तु देव पूजार्थं दुर्दक्षे कारका सर्वे समुद्रा सरदस्तीर्थान जलदानदा आयान्तु देव पूजार्थं दुर्दक्षे कारका ओम आपो वा इदं सर्वं विश्वा भूतान्याप प्राणाव गंगे जमुने च गोदा विसरस्ते नर्मदे सिन्धु कावेरी योजयतेऽस्मिन् सन्निधिं कुरु ओम नरो भवा वरदो भवा सुमुखो भवा सुप्रसन्नो भवा स्थिरासनं कुरु ओम आपो वाजं सर्वं ओम कलशोदकेन पूजा द्रव्याणि संप्रोक्ष देवं संप्रोक्ष आत्मानं संप्रोक्ष गणपतिं प्रार्थयेत् प्रक्षाल्य अटना ओम तथा तदंग शंखो कलशोदकेन शंखं प्रक्षाल्य शालद शंखं आधारे निक्षिप्य शंखे जलमापूर्य गंधपुष्पाक्षतैरभ्यर्च शंखमूले ब्रह्मानमावाहयामि शंखमध्ये विष्णुमावाहयामि शंखहृदये आदित्यमावाहयामि शंखाग्रे गंगा सरस्वतीम् आवाहयामि स्थापयामि पूजयामि शंखादोचं दैवत्यं कुक्षौवरणदैवतं पृष्ठे प्रजापतिस्तत्र अग्रे गंगा सरस्वती तंपरा सागरोत्पन्नो विष्णुर्धृतकरे पूजित सर्वदेवेभ्य पांचजन्य नमोस्तुते पांचजन्याय विद्महे पावमानाय धीमहि तन्नः शंकर प्रचोदयात् शंखोदकेन अभिषेक मंडपादि अभिषेकोपकरणानि एवमात्मानं संप्रोक्ष्य कलशे किञ्चिन्निनीय पुनः शंखं पूरयित्वा आधारे शंखं प्रक्षाल्य आधारे शंखं संस्थाप्य शंखमुद्रां चक्रमुद्रां धेनुमुद्रां प्रदर्श्य प्रणवेन दशवारमभिमन्त्र्या तदंग पीठ पूजां करिष्ये पीठ मध्ये आदर्शिक्ये नमः कूर्माय नमः वराहाय नमः अनन्ताय नमः दिग्गजेभ्यो नमः प्राग्द्वारे द्वारश्रीये नमः धात्रे नमः विधात्रे नमः दक्षिणद्वारे द्वारश्रीये नमः चण्डाय नमः प्रचण्डाय नमः पश्चिमद्वारे द्वारश्रीये नमः जयाय नमः विजयाय नमः उत्तरद्वारे
द्वारश्रिये नमः बलाय नमः प्रबलाय नमः मध्ये चिच्छक्त्यै नमः मायाशक्त्यै नमः क्रियाशक्त्यै नमः दुम दुर्गायै नमः गम गणपतये नमः क्षम क्षेत्रपालकाय नमः तन्मध्ये श्वेतदीपाय नमः श्वेतदीपमध्ये कल्पवृक्षाय नमः कल्पवृक्षस्याधस्तात् दत्तसिंहासनाय नमः दत्तसिंहासन मध्ये श्री सांग सपरिवारमेत सार्ध त्रिकोटिसमेत श्री काशी विश्वनाथ समेत विश्वनाथेश्वर समेत समेत श्री ब्रह्मेन्द्र स्वामी देवताभ्यो नमः त्र्यंबकंयजामहे सुगंधिं पतंग गणपतिं प्रार्थये ओम ओम लम नमस्ते ओम भद्रंगरने विष्णुयामदेवा भद्रं पश्येमाक्षत्रुष्टवागुंसस्तनोभिरायु स्वस्ति नईन्द्र वृद्धश्रवा स्वस्ति नस्ताक्षो अरिष्टने ओम शांति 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 ओम नम नमस्ते गणपतये प्रत्यक्षं दत्तमसी तमेव केवलं कर्तासे तमेव केवलं हर्तासे सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मा नित्यं मृदं वच्मि सत्यं वच्मि अवधातारं अवानुचानवमशिष्यं अवपश्चात्तात् अवपरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् चोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् सच्चिदानन्दाद्वितीयोऽसि प्रत्यक्षं ब्रह्मासि ज्ञानमयोऽविज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठते सर्वं जगदिदं द्वैलयमेष्यति सर्वं जगदिदं तै प्रत्येति भूमिरापो नलो निलो नः चित्तारिव आक्पदाने गुणत्रयातीतः अवस्थात्रयातीतः नेहत्रयातीतः त्वं मूलाधारस्य ज्योति नित्यं त्वं शक्तित्रयात्मकः योग्याध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्व वरुणम् अनुस्वारः परतरः आरेणरुद्धम् पूर्वरूपम् अनुस्वारश्चान्त्यरूपम् ैषाग्ने च विद्यायत्रे छन्दः ॐ गणपतये नमः तन्नोदन्ति प्रचोदयादञ्ज वरदं हस्तेर्बिभ्राणं मोषगद्भयं रक्तं लम्बोदरं शूर्पकर्णकं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैस्तुभोजितं रक्तानुकम्पनं देवं जगत्कारणमच्युतम् आविर्भूतं च हृश्चादो प्रकृते पुरुषात्परम् व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते लम्बोदरायैकदन्ताय विघ्ननाशने शिवसुताय वरदमूर्तये नमः ॐ भद्रं भद्रं ददातो ॐ शान्ति शान्ति शान्तिः महागणाधिपतये नमः प्रार्थनापूर्वकनमस्कारान् समर्पयामि ॐ ॐ त्र्यंबकं यजामहे सुगन्धं पुष्टिवर्धनम् ॐ अथातो रुद्रस्नानार्चनाभिषेकमिदं व्याख्यास्यामः गुरुदेवतीर्थे स्नातो देत्य प्रेतो ब्रह्मचारी शुक्रवासाः तस्य दक्षिणा प्रत्यग्देशे तन्मुखं स्थित्वात्मदेवता स्थापयेत् पितृणे ब्रह्मा तिष्ठतो पादयोर्विष्णुस्तिष्ठतो हस्तयोर्हस्तिष्ठतो वापोरिन्द्रस्तिष्ठतो जठरे अग्निस्तिष्ठतो हृदे सुमस्तिष्ठतो कण्ठे वदमस्तिष्ठन्तो वक्त्रे सरस्वती तिष्ठतो नासयो वायुतिष्ठतो नयनयो चन्द्रालिष्ठेतां कर्णयो अश्वतिष्ठेतां कलारे रुद्रास्तिष्ठन्तो मूर्ध्यादित्यास्ति
तिष्ठन्तो सरस्वती महादेवस्तिष्ठतो पृष्ठायां वामदेवस्तिष्ठतो पृष्ठे विनायके तिष्ठतो पुरदशूले तिष्ठतो पार्वतो शिवाशङ्करो तिष्ठे राम सर्वतो वायुस्तिष्ठतो ततो बहिः सर्वतो निर्वाणामाना परिवृतस्तिष्ठन्तो सर्वे शृङ्गे सर्वा देवताः यथास्थानं तिष्ठन्तो मां रक्षन्तु यजमानगं रक्षन्तु अद्यन्मे वाजिश्रुतः यथालिङ्गमङ्गानि संवृज्य अद्यन्मे वाजिश्रुतः वाग्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणे वाजिन्मे प्राणेश्रुतः प्राणो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणे सूर्यो मे यक्षश्रुतः चक्षुर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणे चन्द्रमा मे मनसः श्रुतः अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रुता श्रोत्रगुम्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आपो मे रेतुः श्रुताः रेतो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ओषधि वनस्पतयो मे लोमः श्रुताः रोमाहृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि इन्द्रो मे श्रुतः बलगुं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पञ्चजन्यो मे मूर्ध्नि श्रुतः मूर्धा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आत्मा वात्मनि श्रुतः आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पुनर्महात्मा पुनराजागात पुनः प्राणः पुनराभूतागात वैशानवृधानः अन्तत्यष्टमृतस्य गोपालिङ्गानि संवृज्य अधैनं गन्धपुष्पाक्षत धूपदीप नैवेद्य ताम्बूलेर्भ्यर्चात्मानं प्रत्यानादयेत् आराधितो मनुष्येश्च सिद्धेर्देवासुराधिभिः आराधयान् भक्त्यात्मां मां ग्रहाण महेश्वर आत्मा वहन्त हर यस्य चेतस श्वेतेर्श्वे सहकेतमद्भिः पाताचरेर्परवद्भिर्मनोज वीराय शीघ्रं मम हव्याय सर्वम् ईशानमावाय आवाहयामीत्यावाच्य मण्डलान्तरतं हृमयं भ्राजमानवभुजं सुचस्फुतं चण्डदीतिमखण्डविग्रं चिन्तयन् मुनिसहस्रेशं शङ्करस्य चरिता कथामृतं चन्द्रशेखर गुणानुकीर्तनं नीलकण्ठ तव पादसेवनं सम्भवन्त मम जन्म जन्मने स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत् तं प्रीतिभावेन लिङ्गेऽस्मिन् सन्निधिं कुरो अवाहितोऽभव स्थापितोऽभव ममाभिमुखोऽभव स्थिरासनं कुरो ततो दक्षिणपार्श्वस्थकलशोदकं कलश गन्धोपाक्षेर्भ्यर्च कलशपूजां कृत्वा शङ्खपूजां कृत्वा ॐ ददङ्ग पीठमध्ये ॐ मथा त्र्यम्बकं यजामहे सुगन्धिं वृष्टिवर्धनम् उर्वारुकवन्दना मृत्योर्मुक्षेयमादो इति स्थापनमुद्रान्तरं चेत्त्वा सद्यो जातं प्रवृद्यामि चावाहनं समर्पयामि सद्यो जाताय वै नमो नमः आसनं समर्पयामि भवे भवेन पाद्यं समर्पयामि अतिभवे भवस्वमामित्यर्घ्यं समर्पयामि भवोद्भवाय नमः चाचमणिं समर्पयामि वामदेवाय नमः इति स्नानं ज्येष्ठाय नमः वस्त्रं श्रेष्ठाय नमः इत्युपवीतं रुद्राय नमः आभरणान् समर्पयामि कालाय नमः गन्धं समर्पयामि कलविकरणाय नमः इत्यक्षदान् धौलाक्षदान् समर्पयामि बलविकरणाय नमः पुष्पं समर्पयामि बलाय नमः धूपम् बलाय नमः धूपमाघ्रापयामि बलप्रमथनाय नमः साक्षाद्दीपन्दर्शयामि सर्वभूतदमनाय नमः नैवेद्यं निवेदयामि सर्वभूतदमनाय नमः नैवेद्यं निवेदयामि नैवेद्यं पण्डु तीसुकोवनि
శరీరమాద్యం ఖలు ధర్మ సాగర అపానాయ స్వాహా వ్యానాయ స్వాహా ఉదానాయ స్వాహా సమానాయ స్వాహా మధ్యే మధ్యే ఉదక పానీయం సమర్పయామే అమృతావిధాంసే ఉత్తరాపోషం హస్త ప్రక్షాళనం పాద ప్రక్షాళనం శుద్ధ ఆచమనీయం సమర్పయామే మనోన్మనా ఇన్వః తాంబూలం సమర్పయామే అఘోరేభ్యైతి నీరాజనో ఎందుకు తీసే ओम हिरण्यपात्रम मधो पूर्णं ददाते ओम हिरण्यपात्रम मधो पूर्णं ददाते मधव्योदानीति एकधा ब्रह्मण वरदे एकधैव यमानायस्ते जोदधाति नीराजं संदर्शयामि नीराजनान्ते शुद्ध आचमनीयं समर्पयामि దక్షాంధారయామే తత్పురుషాదే మహాదేవా ధీమహి తన్నార్ధప్రచోదయాతో మంత్రపుష్పాంజలిం సమర్పయామే ఈశానసర్వయుజ్యానామీశ్వర సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్ బ్రహ్మశివో మే అస్తు సదాశివో ప్రదక్షనమస్కారాన్ సమర్పయామే భవాయ దేవాయ నమః అర్కవృషం సమర్పయామే శర్వాయ దేవాయ నమః చంపకవృషం సమర్పయామే ఈశానాదేవాయ నమః పుణ్ణాగవృషం సమర్పయామే పశుపతయే దేవాయ నమః నంద్యావర్తవృషం సమర్పయామే రుద్రాయ దేవాయ నమః పాటలవృషం సమర్పయామే ఉగ్రాయ దేవాయ నమః బృహదేవృషం సమర్పయామే భీమాయ దేవాయ నమః సమర్పయామే మహతో దేవాయ నమః మహాదేవ దేవాయ నమః దూరవృషం సమర్పయామే భవస్య దేవసపత్యే నమః పుష్పం శర్మస్య దేవసపత్యే నమః పుష్పం ఈశానస్య దేవసపత్యే నమః పుష్పం దేవసపత్యే నమః పుష్పం సమర్పయామే రుద్రస్య దేవసపత్యే నమః పుష్పం సమర్పయామే దేవసపత్యే నమః పుష్పం సమర్పయామే దేవస్య దేవసపత్యే నమః పుష్పం సమర్పయామే మహతో దేవసపత్యే నమః భవన్ దేవం తర్పయామే సర్వం దేవం తర్పయామే ఈశానం దేవం తర్పయామే పశుపతిం దేవం తర్పయామే రుద్రం దేవం తర్పయామే ఉగ్రం దేవం తర్పయామే భీమం దేవం తర్పయామే మహాంతం దేవం తర్పయామే భవస్య దేవసపత్యం తర్పయామే సర్వస్య దేవసపత్యం తర్పయామే ఈశానస్య దేవసపత్యం తర్పయామే పశుపతే దేవసపత్యం తర్పయామే రుద్రస్య దేవసపత్యం తర్పయామే ఉగ్రస్య దేవసపత్యం తర్పయామే భీమస్య దేవసపత్యం తర్పయామే మహతో దేవసపత్యం తర్పయామే తర్పయిత్వా తత్పురుషాచి మహాదేవా ధీమహి తన్నోర్ధ ప్రచోదయాతో అఘోరేభ్యోఘోరేభ్యో ఘోర ఘోరేభ్య సర్వేభ్య సర్వేభ్యోపేభ్య యథాశక్తి విద్యుదాయితే జిత్వా ఓం మధేన మాశమాశాస్తే ఓం ఆశా ఆస్తే యంజమానోసో ఆయాశా ఆస్తే సుప్రజాస్తమాశా ఆస్తే సజాతవనస్యామాశా ఆస్తే ఉత్తరాం దేవయజ్యామాశా ఆస్తే భూయోహ విష్కరణమాశా ఆస్తే దివ్యంధామాశా ఆస్తే విశ్వం ప్రియమాశా ఆస్తే యదనేన హవిషాశా ఆస్తే తదశ్చాత్తదుర్ధ్యాత్ తదస్మై దేవారాసంతాం తదగ్నిర్దేవో దేవేభ్యో వనదే వయమగ్నేర్మానుషా ఇష్టంచ వేదంచ ఉభేజనోద్యావా పృథివే అగుంభస్వాదాం ఏకతిర్వామస్సేదంచ నమో దేవేభ్యః చండీశ్వరాయ నమః పూర్వ నిర్వాల్యం విసృజ్య పంచామృతం ఓం ఆప్యాయ ఓం సంచ ఓం ఆపోహిష్ఠామయోపవస్థాన ఊర్జేత ధాతన మహేర్ణాయ చక్షసే యోగశివతమోరసస్తస్య భాగయ దేహనః ఉషదేవ మాతరః తస్మారంగమామభోయస్య క్షయాయ నిమ్రః ఆపోజయ ధాతనః ఓం
ओम आप्यायस्य समेधते विश्वतः सोम वृष्टियम् भवावायस्य संगते सद्यो जातम् प्रवद्यामि सद्यो जाताय वे नमो नमः भवे भवे नादि भवे भवस्वाम् भवोद्भवाय नमः पयसा स्नपयामि शुद्धोदकेन स्नपयामि दधिक्रावण्डा अकारिषं कृष्णोरश्वस्य वाजिनः सुरभिनो मुखागरत्प्रणायोगं सुचारुशतो देवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतनमाय नमो मनोन्मनाय नमः स्नपयामि शुद्धोदकेन स्नपयामि ॐ घृतं विमिक्षर घृतमस्य योनिर्घृते श्रुतो घृतमस्य धामा अनुश्वतमावहमादय स्वस्वाहा घृतं विषभक्षि हव्यम् अघोरेभ्यो घोरेभ्यो सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः आज्येन स्नपयामि शुद्धोदकेन स्नपयामि मधुवातारुताजिते मधुक्षरन्द्रसिंहवः माध्येन सन्तोषधे मधुनग्नमुतोषसि मधुमत्पार्थिवकुम्भजः मधुद्योरस्तनः पिता मधुमान्यो वनस्पतिर्मधुमागुम्भस्तुर्यः माध्वेरावो भवन्तु नः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मधुना स्नपयामि शुद्धोदकेन स्नपयामि स्वादुप्पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवे तु नाम्ने स्वादुर् मित्राय वरुणाय वायवे बृहस्पतये मधुमां ददाभ्यः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो शर्करया स्नपयामि शुद्धोदकेन स्नपयामि फलोदकस्नानम् या फलनीर्या फला अपुष्पाया याश्च पुष्पिणेः बृहस्पतिप्रसूतास्तानो मुञ्चन्द्वगुम्हसः मानो महान्तमुत मानो अर्भकम् मानवोक्षन्तमुत मानवोक्षितम् मानो वधेर्पितरम् मोत मातरम् प्रियामानस्तनुवो रुद्ररेषोदकस्नानन्तरम् गन्धोदकस्नानम् गन्धद्वाराम् दुराधर्षाम् नृत्यभुष्टाङ्गरेषे ईश्वरे गुं सर्वभूतानां तामिहोपव्वये श्रिया गन्धोदकस्नानन्तरम् अक्षतोदकस्नानम् आजने ते पराजने दूर्वारोहन्तु पुष्पिणी हृदाश्च पुण्डरीकानि समुद्रश्च गृहाय मे अक्षतोदकस्नानन्तरम् पुष्पोदकस्नानम् वापाम् पुष्पम् वेदाम् पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपाम् पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति पुष्पोदकस्नानन्तरम् सुवर्णोदकस्नानम् तत् सुवर्णकम् हिरण्यमभवतो तत्सुवर्णस्य हिरण्यस्य जन्म य एवम् सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मनाभवति सुवर्णोदकस्नानन्तरम् रुद्राक्षोदकस्नानम् त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकम् बन्धनान् मृत्योन्मुक्षीयवामृदात् भस्मोदकस्नानम् मानो महान्तमुत मानो अर्भकम् मानोक्षन्तमुत मानोक्षितम् मानो मधेरम् मोत मातरम् प्रियामानस्तनुवो रुद्ररेषः भस्मोदकस्नानम्
मानो महान्दमुतमानो अर्भकं मानवक्षन्दमुतमानवक्षितं मानो पितरं मोदमातरं प्रियामानस्तनवो रुद्रदीर्षः दिल्वोदकस्नानं मानस्तोकेतनये मान आलिशमानो गोषमानो अश्वेतदीर्षः वीरान् मानो रुद्रभामिदो वधेर्हविष्मन्तो नमसा विधेमते पूर्वाङ्कुरोदकस्नानम् कांडा परुष परुष परे देवानोदोर्वे प्रदनुसहस्रेण शतेन च मलापकर्षणस्नानम् आपोहिष्ठामयो भुवस्तानौ वेदधादना महेरणाय चक्षसे यो वशिवतमोरसस्तस्य भाजयते हनः उषरेव मातरः तस्मारङ्गमामवो यस्य क्षया यजिन्वथा आपो जनयथा जनः आपो वा इदकम् सर्वम् वरुणम् प्रपद्ये तीर्थम् मे देहि याचितः यन्मया भुक्तमसाधूनाम् पापेभ्यश्च प्रतिग्रहः यन्मे मनसा वाचा कर्मणा वा दुष्कृतम् कृतम् तन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तु पुनः पुनः नमोऽग्नये सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्यै नमोऽद्भ्यः यदपां क्रूरं यदमेध्यं यदशान्तं तदपगच्छदात् अत्याशनात् ते पानाद्यच्च उग्रात् प्रतिग्रहात् तन्नो वरुणो राजा पाणिनाह्यपमनशतो सोऽहमपापो विरजो निर्मुक्तो मुक्तकिल्बिषः नागश्च पृष्ठमारुह्य गच्छेद्ब्रह्मसलोकताम् यश्चाप्सुवर्णः स्वपनात्वघमर्षणः इमं मे गङ्गे यमुने सरस्वति श्रुतुद्रिस्तोमगं सजता परिष्णया असिक्तया परदृधे वितस्तयाज्ये गेये शृणुष्यातु शोभया कृतं च सत्यं चाभिधात्तपसोऽध्यजायत ततो रात्रिरजा च ततः समुद्रो अर्णवः समुद्रादर्णवाधि संवत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशे सूर्याचन्द्रमसो धाता यथा पूर्वमकल्पयतो दिवं च पृथिवीं चान्तरिक्षमथो सुवः यत्पृथिव्यागुम् व्रजस्वमान्तरिक्षे विरोदसे इमागुस्तदापो वरुणः पुनात्वघमर्षणः पुनन्तमसवः पुनातु वरुणः पुनात्वघमर्षणः एष भूतस्य मध्ये भुवनस्य गोप्ता एष पुण्यकृतान् लोकानेष मृत्योर्हिरन्मयो या वा पृथिव्योर्हिरन्मयगुं सग्श्रुतगुं सुमः सनस्सुवस्सगुं सुजाधे आर्द्रं जलति ज्योतिरामस्मे ज्योतिर्ज्वलति ब्रह्मामस्मे यो हमस्ति ब्रह्मामस्मे अहमस्ति ब्रह्मामस्मे अहमेवाहं माञ्जो विश्वाहा अकार्यकार्यवकीर्णेस्तेरोभ्रो नः गुरुकल्पकः वर्णोपावघवर्षणस्तस्मात् पापात् प्रमुच्यते रजो भूमिस्त्वमागुं रोदयस्व प्रमदन्ति धीराः आक्रान् समुद्र प्रथमे विधर्मं जनयन् प्रजा भुवनस्य राजा वृषा पवित्रे अधिसानो अव्ये बृहत्सोमो वावृदे सुवान इन्दुः अपहस्य श्रीरुद्रस्य प्रश्नस्य अघोरजे अनुष्टुप् छन्दः शङ्करश्रमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्य श्रुतो देव अग्निकृतचरमायामिष्टकायागं शतरुद्रियेजपाभिषेके विनियोगः सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रोऽनुष्टुभः तिस्रः पङ्क्तयः सप्तानुष्टुभः द्वेजगत्यो परमेष्ठेऽर्चिः श्रीसाम्ब सदाशिवप्रीत्यर्थे साम्ब सदाशिवाराधने विनियोगः अग्निहोत्रात्मे अङ्गुष्ठाभ्यां नमः दर्शपूर्णमासात्मे तर्जनेभ्यां नमः चातुर्मास्यात्मे मध्यमाभ्यां नमः निरूढपरिबन्धात्मे अनामकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः
सर्वकृत्वात्मने करदरकर पृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दशपूर्णमासात्मने कृते स्वाहा चातुर्मास्यात्मने शिखाय पृष्ठो निरोधपजन्धात्मने देवगायम् ज्योतिष्ठोवात्मने नेत्रत्रयाय वोषधो सर्वकृत्वात्मने हस्ताय फट भूद्भुवस्वरोमिदिग्बन्धा ध्यानम् आपातालनभस्थलान्तभुवन ब्रह्माण्डमाविस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविनसत्पूर्णेन्दुवान्ताभृदये हस्तोकापृथमेकपीशपनिशम् रुद्राणुवाकाञ्जपन्न ध्यायेदीप्सितसिद्धये ध्रुवपदम् विप्रोभिञ्जेच्छिवम् ब्रह्माण्डव्याप्तदेहापतिदेहवृता भासमाना भुजङ्गैः कण्ठे कालाः कवर्ताः कलितशिशिकराश्चण्डकोदण्डहस्ताः त्रिक्षारुद्राक्षभोषाः प्रणतभयहराः शम्भवा मूर्तिभेदाः रुद्राश्रीरुद्रसोक्तप्रकटितविभवानः प्रयच्छन्तु रोक्ष शञ्च मे मयश्च मे प्रियञ्च मेऽनुकामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे मत्स्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञातृञ्च मे सोश्च मे प्रसोश्च मे तीरञ्च मे लयश्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे शुरञ्च मे शयनञ्च मे सूषा च मे सुजनञ्च मे ॐ नमो भगवते रुद्राय रुद्रमण्डलबुधोदयशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यातयिषु शिवतमा शिवम् बभूवते धनुः शिवादद्यायातवतया नो रुद्रविणया याते रुद्रशिवातनोरघोरापापकाशिनी मयानस्तनुवासन्तमया गिरिशन्ताभिजाकशेः यामिषङ्गेशन्तहस्तेऽभिहर्षस्तवे शिवाङ्गेत्रदाङ्कुरुमाहिपुंसे पुरुषम् जगत शिवे धवचसात्तारे साक्षावदामसि यथा नः सर्वमिद्यगत यक्ष्मकम् सुमनातर अध्यबोधरधिभक्ता प्रथमो देव्योऽभिषग अहेतुश्च सर्वाञ्जम् भयम् सर्वाश्च यातु धान्यः असौ यस्ताम्रोऽर्णौत बभ्रस्व मङ्गलः ये चेमागम् रुद्राभितो दिक्षश्च दासहस्रशो वैशाम्भेडैमहे असौ यो वसर्पतिनीरग्रीवो विलोहितः उदैनम् गोपादृशम् नदिशम् नुदहार्यः उदैनम् विश्वाभूतानि सदिष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीदृशे अथो ये अस्य दत्पानो हन्तेभ्यो करम् नमः रमुञ्जधन्वनस्तमुभयोरार्तियोर्जाम् याश्च देहस्तैषः प्रयाता भगवो वप अवदत्यदनुष्टगुम् सहस्राक्षशतेषु हे विशेषशल्यानाम् मुखाशिवो नः सुमना भव वेद्यन्धरः कपर्दिनो विशल्यो बाणभागुम् मुदा अनेशन्दस्येषव आपुरस्य निषङ्गतिः या देहेतरमे दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वदस्तमयक्ष्मया परिभ्रुज नमस्ते अस्त्वायुधायानादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यान्तवधन्वने परिते धन्वनो हेतिरस्मान् ऋणत्तु विश्वतः अथो जयिषुधिस्तवारे अस्मन्निधे हितम् नमो हिरण्यवाहवे सेनान्ये दुशाञ्जपतये नमो नमः वृक्षेभ्यो हरिकेशे पशूनाम् पदये नमो नमस्तस्मिन् जरायुत्पिषीमते पथीनाम् पदये नमो नमापभृषाय विद्याविने नानाम् पदये नमो नमो हरिकेशायोपवीतिने पुष्टाणि पदये नमो नमो भवस्य हेत्ये जगताम् पदये नमो नमो रुद्राय तदायिने क्षेत्राणाम् पदये नमो नमः सुहृताय हन्त्याय वनानाम् पदये नमो नमो रोहिताय स्तपदये वृक्षाणाम् पदये नमो नमो मृणे वाणिजाय रक्षाणाम् पदये नमो नमो भुवन्तये वारिवस्कृतायौ
औषधीनां पदये नमो नमः चैर्घोषाया क्रन्दयते पत्तीनां पदये नमो नमः कृच्छभीताय धावते सत्तनां पदये नमः नमः सहमानाय निव्याधिनाव्याधिनीनां पदये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पदये नमो नमो निषङ्गणैषु श्रीमते तस्कराणां पदये नमो नमो वञ्चते परिवञ्चते स्थालूनां पदये नमो नमो निजेरवे परिचरायारण्यानां पदये नमो नमः सृगायुभ्यो यथागुंसद्भ्यो मुष्णतां पदये नमो नमो सिमद्भ्यो नक्तञ्जरभ्यः प्रणन्तानां पदये नमो नमो स्नेहिणे गिरिचराय कुरुञ्जानां पदये नमो नम इषमद्भ्यो धन्वाविद्भ्यश्च भो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च भो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च भो नमो नमास्यद्भ्यो विभ्यद्भ्यश्च भो नमो नम आसीनेभ्यश्च यानेभ्यश्च भो नमो नमस्तवद्भ्यो जाग्रद्भ्यश्च भो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च भो नमो नमः सभाभ्यो सभापतिभ्यश्च भो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च भो नमः नमोऽभ्याजनेभ्यो विविध्यन्तेभ्यश्च भो नमो नम उपणाभ्यस्त्रिगुं हरेभ्यश्च भो नमो नमो कृत्येभ्यो कृत्सपतिभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमो महद्भ्यः शुल्लकेभ्यश्च भो नमो नमो हृदिभ्यो हृदेभ्यश्च भो नमो नमो हृदेभ्यो हृदपदेभ्यश्च भो नमो नमः सेनाभ्यस्येनारेभ्यश्च भो नमो नमः क्षत्रभ्यः सङ्ग्रहेभ्यश्च भो नमो नमः सक्षद्वारतकारेभ्यश्च भो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च भो नमो नमः पुञ्जष्टेभ्यो निषादेभ्यश्च भो नमो नमः ऋषिभ्योदन्मकृद्भ्यश्च भो नमो नमो मृगेभ्यश्च निभ्यश्च भो नमो नमः शभ्यः शपदिभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कवर्दिने च व्यद्रगेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च चिपविष्टाय च नमो मेदुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आदवे चाधिराय च नमः शेभ्याय च शेभ्याय च नमः ऊर्ध्याय च वस्वन्याय च नमः स्रोतस्याय च द्वेभ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुभेणाय च आशुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो जन्तुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु हिमते च नमस्तीक्ष्णे च वेदायुधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च वत्स्याय च नमः काट्याय च नेत्याय च नमः सूद्याय च रस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेध्याय च विद्युत्याय च नमः ईर्ध्याय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ते च हनीयते च नमो वृक्षेभ्यो हरिकेशे
भ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्तराय च नमः शिवाय च शिवतराय च नमः शेर्ष्याय च कोल्याय च नमः भार्याय च भार्याय च नमः प्रदरणाय चोत्तरणाय च नमः आचार्याय च राज्याय च नमः शस्प्याय च भेन्याय च नमः श्रीगत्याय च प्रवाह्याय च नम इरण्याय च प्रवच्छाय च नमः किरुंशिराय च क्षयणाय च नमः कवर्दिने च पुरस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गर्भहेष्ठाय च नमः हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोभ्याय चोरभ्याय च नमः ऊर्व्याय च सोम्याय च नमः पर्ण्याय च वर्णसज्जाय च नमोपगमाणाय चाभिग्मदे च नमः अक्षिरतेज प्रकृतते च नमो वग्रिकेभ्यो देवानागुम्भृदयेभ्यो नमो वृक्षेणकेभ्यो नमो जन्मत्केभ्यो नमानर्हतेभ्यो नमामे वत्केभ्यः द्रावे अन्धस्पदे दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माभिर्मा रोमो येषां किं च नाम मद या ते रुद्रशिवा धनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे भजिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोदनो मयस्कृते क्षयद्वीराय नमसा विधेमते यच्छन्दयोश्च मनुरायजे पिता ददश्याम तव रुद्र प्रणीतौ मानो महान्तमतमानो अर्भकम् मानौ क्षन्तमतमानौ क्षितम् मानो वदे फिरम् मोदमातरम् प्रियामानस्तनुवो रुद्ररीर्षः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषुरीर्षः वीरान्मानो रुद्रवामिदो वदेर्हरिष्मन्तो नमसा विधेमते आराते भोद्भवदपोरुषघ्ने क्षयद्वीराय सुन्नमस्मे ते अस्तु रक्षा च नो अधिजरेम प्रो यथा च न शर्मयच्छद्विवरः सुहेष्वरङ्गर्थसंयुवानम् मृगन्न भीममुपहत्नमुग्रम् मृडाय रुद्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धु सेनाः परिणा रुद्रस्य हेदरवृणद्व परिद्वेषस्य दुर्मतिरघायो अवस्थिरामगबध्यस्तनुश्रमीभस्तोकायतनयाय मृगया मेहुष्टमशिवतम शिवो नस्तुमना भव परमे वृक्षायुधम् निधाय कृत्यम् वदानाचर पिनाकम् बिभ्रदागैः विकीर्तविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकम् हेतयोऽन्यमस्मन्निव बन्धुराः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृते सहस्राणि सहस्रशो ये रुद्रारिभूम्याम् तेषामुम् सहस्रयोजने बधन्वानि तन्मसे अस्मिन्महत्यर्णवेऽन्तरिक्षे भारे नीलग्रीवा श्रीगण्ठाः सर्वाः क्षमाचराः नीलग्रीवा श्रीगण्ठादिवकम् रुद्रा उपश्रिताः ये वृक्षेषु तस्मिन् जना नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिगासत्वपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पदाम्बधिरक्षयैरभिरायद्युधः ये तीर्थानि प्रचरन्ति शिवाबन्धोऽनुषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्राविदस्थिरे एतावं सहस्रयोजने वधन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिव्ये सामन्नं वातो परिषमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो वेचेर्दशोर्ध्वाचेभ्यो नमस्ते नो मृणयन्तु देयं ग्रीष्मायस
भोजंधामे यजामहे सुगन्धिम् मुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षेयमामृतात् यो रुद्रो अग्नो यो अप्सुय ओषधेश यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिः रुद्रो वा विशान्तकः नमो रुद्राय विष्णवे मृत्युमे पाहि सदाशिव अग्ना विष्णो सजोषदे मावद्धन्तु वाङ्गयः निन्द्रैर्वाजैभिरागतम् वाजस्तमे प्रहस्तमे प्रहस्तमे प्रतिष्ठमे हीतिष्ठमे कृतिष्ठमे स्वरस्तमे श्लोकस्तमे श्रावस्तमे चतुष्टमे ज्योतिष्ठमे सुरस्तमे पाणस्तमे पाणस्तमे ज्ञानस्तमे दुष्टमे दृष्टन्तमाधीतन्तमे वाक्षमे मनश्चमे चक्षुष्टमे श्रोत्रन्तमे दक्षस्तमे वरन्तम ओजस्तमे दहस्तमादिष्टमे जराजम आत्मादमे धनोश्चमे धर्मदमे कर्मदमेन्द्रानि तमे स्थानिजमे परोपंशिजमे शरीराणिजमे ज्येष्ठन्तमाधिपत्यन्तमे मन्यष्टमे कामश्चमे वष्टमेऽम्भष्टमे देवाजमे महिमाजमे परिमाजमे पितृभाजमे वर्ष्याजमे द्राभुयाजमे वृद्धन्तमे वृद्धिष्टमे सत्यञ्जमे श्रद्धाजमे जगच्चमे धनन्तमे वशश्चमे त्रिषष्टमे क्रीडाजमे मोदश्चमे जातञ्जमे जनिष्यमानन्दमे सोक्तञ्जमे सुरगञ्जमे वित्तञ्जमे वेद्यन्तमे भूतञ्जमे भविष्यच्चमे सुगञ्जमे सुपथञ्जमर्धञ्जमरुद्धिष्टमे कृतञ्जमे कृत्यष्टमे मदिष्टमे सुमदिष्टमे षञ्जमे मयष्टमे प्रियङ्गमे नुकामष्टमे कामष्टमे सोमनशष्टमे भद्रञ्जमे श्रेयश्चमे वस्यष्टमे यशश्चमे भगश्चमे द्रविडङ्गमे यन्दाजमे भर्दाजमे जयवष्टमे ऋतुष्टमे विष्वन्तमे महष्टमे संवृतमे ज्ञात्रम् च मे सोऽष्टमे प्रथोऽष्टमे श्रीरञ्जमे रयश्च मरुदञ्जमे मृतञ्जमे यत्पञ्जमे नामयज्ञमे जीवादुष्टमे दीर्घायुत्पञ्जमे न मृत्यञ्जमे भयञ्जमे सुगञ्जमे शयञ्जमे दोषाजमे सुदिनञ्जमे भोपुर्जमे सोदृदाजमे वयश्चमे रथश्चमे घृतञ्जमे मधुतमे दग्निष्टमे धेष्टमे गृहिष्टमे वृष्टिष्टमे जयन्तञ्जमहोद्भिद्यञ्जमे वयश्चमे राजश्चमे पुष्टञ्जमे पुष्टिष्टमे विभुजमे प्रभुजमे उत्तमे भोजश्चमे पूर्णञ्जमे पूर्णतरञ्जमे क्षुष्टमे कूजवाष्टमेऽन्नञ्जमे क्षुत्रमे विहयश्चमे जवाष्टमे महाराष्टमे तिराष्टमे मध्वाष्टमे सल्वाष्टमे गोधूमाष्टमे हसुराष्टमे प्रियङ्गवश्चमे नवश्चमे श्यामाकाष्टमे निवाराष्टमे अश्वाजमे मृत्युकाजमे गेयश्चमे पर्वदाष्टमे जगदाष्टमे वनस्पतयश्चमे हिरण्यञ्जमे यष्टमे श्रीरञ्जमे प्रभुष्टमे श्रावञ्जमे लोहञ्जमे अग्निश्चमाश्चमे वीरदश्चमोदयश्चमे कृष्णपत्यञ्जमे कृष्णपत्यञ्जमे ग्राम्याष्टमे पशुवारण्याश्च यज्ञेन कल्पन्ताम् वित्तञ्जमे वित्तिष्टमे भूतञ्जमे भूतिष्टमे वसुजमे वसतिष्टमे कर्मजमे सर्गश्चमेऽर्थश्चमयेमश्चमैरिष्टमे गतिष्टमे अग्निश्च महेन्द्रश्च मे सोमश्च महेन्द्रश्च मे सविताज महेन्द्रश्च मे सरस्वती च महेन्द्रश्च मे भूषाज महेन्द्रश्च मे बृहस्पतिश्च महेन्द्रश्च मे मित्रश्च महेन्द्रश्च मे वरुणश्च महेन्द्रश्च मे पष्टा च महेन्द्रश्च मे धाराज महेन्द्रश्च मे विष्णुश्च महेन्द्रश्च मे शिरौ च महेन्द्रश्च मे मरुदश्च महेन्द्रश्च मे विश्वे च मे देवान्दश्च मे पृथिवी च महेन्द्रश्च मे अन्तरिक्षम् च महेन्द्रश्च मे द्यौश्च महेन्द्रश्च मे महेन्द्रश्च मे मूर्धातु महेन्द्रश्च मे प्रजापतिश्च महेन्द्रश्च मे अगुंशश्च मे रश्मिश्च मे राभ्रश्च मे धृपतिश्च मौपागुंशश्च मेन्दर्यामश्च महेन्द्रवायवश्च मे मयित्रावरणश्च महाश्वनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्धेदाग्रहणश्च मे वैष्णदेवश्च मे ध्रुवश्च मे वैश्वानरश्च वजग्रहाश्च मे जग्राह्याश्च महेन्द्राग्निश्च मे वैष्णदेवश्च मे मरुदधियाश्च मे महेन्द्रश्च महादित्यश्च मे सावित्र श्च मे सारस्वतश्च मे पौष्टश्च मे पाग्नी वदश्च मे हारियो जनश्च मे इर्मश्च मे बर्हिश्च मे वेदिश्च मे धुष्णियाश्च मे सुरश्च मे द्वदाश्च
मे ग्रवाणश्च मे स्वरवश्च मे धिरवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभिश्च माधवनीयश्च माग्नेयश्च च मे हरिद्वारं च मे गृहाश्च मे सदश्च मे पुरोराशाश्च मे वरदाश्च मे वरदश्च मे स्वगाकारश्च मे अग्निश्च मे धर्मश्च मे ऋकश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे ऋतुश्च मे ऋतुश्च मे द्यौश्च मे सत्वरि गुलयो दिशश्च मे यज्ञेन कल्पने आदित्य मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुदुश्च मे व्रतं च मे होरात्रयोर्वृषाभ्यारथनन्दरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रविश्च मे त्र्यवी च मे दुत्यवाच्च मे दुत्योषे च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्योषे च मे पष्टवाच्च मे पष्टौषे च मोक्षा च मे वशा च मर्षवच्च मे वेहश्च मे अड्वाञ्च मे धेनुश्च आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् ज्ञानो यज्ञेन कल्पताञ्जक्षरयज्ञेन कल्पताश्रोत्रयज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् नमस्ते अस्तु दन्वने बाहुभ्यामुदते नमः यात इषश्रुतमाशुवम् बभूवते धनुः शिवातरब्द्यायातवतया नो रुद्रमिडया याते रुद्रशिवातनोरघोरापापकाशिनी यथा नः सर्वविद्यकथयक्ष्मकम् समनासत हद्यवोचदति वक्ता प्रथमो देव्याभिषक अहेकश्च सर्वाञ्जम्भयन् सर्वाश्चयादुधान्यः असौ यस्ताम्रो अरुणौ तपभ्रस्व मङ्गलः ये देवागम् रुद्राभितादिक्षश्रुतास्सहस्रतो वै सागुम् मेढयीमहे असौ यौवसर्पति नीलग्रीवो विलोहितः उदयनम् गोपादृशन्दृशन्नदहार्यः उदयनम् विश्वाभूतानुषदृष्टो विडयाचिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो जयस्य सत्त्वानो हन्तेभ्यो करम् नमः प्रमञ्जरन्वरस्तमुभयोराग्नियोर्जाम् याश्च देहस्तैषः पराता भगवो गपावधत्यधरस्तगुम् सहस्राक्षरदेषु हे विशेर्यशल्यानाम् मुखाशिवो नः सुमना भव यद्यन्तरत्वमर्दिनो विशल्यो बाणवागुम् मुखा अनेशन्यस्येष वा पुरश्चरिसङ्गतिः यादेः धर्मे दृष्टमहस्ते बभूवते धनो तयास्मान् विश्वदस्तमयक्ष्मया परिभ्रुज नमस्ते अस्मायुधायाना तताय विष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव जन्मने पयते जन्मनो हेतिरस्मान् गृणक्तु विश्वतः अथो जयस्तवारे अस्मन्ने हितम् नमो हिरण्यबाहवे सेनान्ये दिशाम् च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पदये नमो नमस्तस्मिञ्जराय पृषेपदेपदीनाम् पदये नमो नमो भग्नुषाय विद्याधिनेन्नानाम् पदये नमो नमो हरिकेशायोपवीरिणे पुष्टानाम् पदये नमो नमो भवस्य हेत्रे जगताम् पदये नमो नमो रुद्रायादाविने क्षेत्राणि पदये नमो नमः सूराय वनानाम् पदये नमो नमो रोहिताय स्तपदये रुद्राणाम् पदये नमो नमो मन्द्रणे वाणिजाय यक्षाणाम् पदये नमो नमो भवन्तये वारिवस्त्रदायौषधीनाम् पदये नमो नमो उच्चैर्घोषाय कन्धये देवतीनाम् पदये नमो नमः कृष्णवीताय धावते सत्त्वनाम् पदये नमः नमः सामानाय नद्याभ्या
अदिनीनां बलये नमो नमः कदुहाय शंखे सुदेनानां बलये नमो नमो शंखे तस्कराणां बलये नमो नमो वंदते परिवंदते स्थायूनां बलये नमो नमो ऋतेरवे परिजनाय रम्यानां बलये नमो नमः श्रीकाद्विघोरघाकुंभद्वावृष्णदां बलये नमो नमो श्रीमद्वाग्रन्थरद्वयप्रवृन्दानां बलये नमो नमो स्नेहणे गिरिजराय वलुञ्जानां बलये नमो नमः श्रीमद्वाभो नमो नमादन्मानेभ्य प्रतिदधानेभ्यश्चो नमो नमागच्छद्योगश्रियद्भ्यश्चो नमो नमोऽस्यद्योगविद्यद्भ्यश्चो नमो नमासीनेभ्यश्चयानेभ्यश्चो नमो नमस्तवद्भो याज्ञद्भ्यश्चो नमो नमस्तिष्ठद्योधावद्भ्यश्चो नमो नमस्तभाग्यस्वभावेभ्यश्चो नमो नमो अश्वेभ्योऽश्वपरेभ्यश्चो नमः नमाभ्यादने विभिद्यन्तेभ्यश्चो नमो नमो गणाभ्यश्चो नमो नमो गणेभ्यो वृत्सपदेभ्यश्चो नमो नमो उग्रादेभ्यो उग्रादपदेभ्यश्चो नमो नमो गणेभ्यो गणपदेभ्यश्चो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चो नमो नमो महाद्भ्याक्षल्यकेभ्यश्चो नमो नमो रथेभ्यो रथेभ्यश्चो नमो नमो रथेभ्यो रथपदेभ्यश्चो नमो नमस्ते ेभ्यश्चो नमो नमः चतुर्भ्यः सङ्ग्रहेभ्यश्चो नमो नमस्तकारेभ्यश्चो नमो नमः कुलालेभ्य कर्मारेभ्यश्चो नमो नमः पुञ्जेष्टेभ्यो नमो नमः शकृद्भ्योधनभ्यश्चो नमो नमो मृगेभ्यश्वनिभ्यश्चो नमो नमः स्वभ्यश्वभरिभ्यश्चो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय श्रीगण्ठाय च नमः कवर्दिने दव्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शुभविष्टाय च नमो मेधुष्टमाय केशुमते च नमो रघुसाय च वामनाय च नमो गृहे च वर्षीयसे च नमो वृन्दाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः समेधाधिराय च नमः शेभ्याय च शेभ्याय च नमः ऊर्म्याय रावस्वन्याय च नमः स्रोतस्याय दीप्याय नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो च कन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो जाम्याय च क्षेम्याय च नमोर्भर्याय च कल्याय च नमः श्लोक्याय चावसाम्याय च नमो कन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशेनाय च सुरथाय च नमः शूराय चावभिन्दरे च नमो कर्मिणे च नमो भिल्मिणे च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो दुष्णवे च प्रविशाय च नमो दूताय च प्रहयाय च नमो निषङ्गिणे च सुजमने च नमस्तीक्ष्णेशवे च युधिने च नमः स्वायुधाय च सुसङ्गमे च नमः श्रुत्याय च पथ्याय च नमः कार्ड्याय च नेप्याय च नमः सोऽद्याय च तस्याय च नमो नाद्याय च वैषण्डाय च नमः कोऽप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेध्याय च विद्युत्याय च नमेभ्याय च दत्याय च नमो वाच्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे बधाय च रूपे बधाय च नमो अङ्गे जहनीय च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे नमयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शुभदराय च नमस्तेच्छाय च कौल्याय च नमः पार्याय च भार्याय च नमः करणाय चोत्तरणाय च नमाचार्याय च भार्याय च नमः शस्याय च भेण्याय च नमस्य गत्याय च प्रवार्याय च नमः हिरण्याय च प्रवक्षाय च नमः क्योंशराय च क्षयणाय च नमः प्रवर्तने च पुरस्तये च नमः कोष्ठ्याय च गैयाय च नमः स्तल्प्याय च गैयाय च नमः काट्याय च परेष्ठाय च नमः हृदयाय च निवेश्याय च नमः पान्धव्याय च रजस्याय च नमः शुष्काय च हर्त्याय च नमः लोप्याय लोलप्याय
शिवा विश्वा हरेषजे शिवा रुद्रस्य भेषजे दया नो मृडजीवसे शिवागम् रुद्राय दधसे प्रवर्तिने क्षयद्वीराय प्रभरामहे मतिम् यदा समसद्विपदे चतुष्पदे विश्वम् भुष्टङ्ग्रामे अस्मिन्ननादुरम् प्रधानो रुद्रोदनो वयस्थिर क्षयद्वीराय नमसा विधेमते यच्छञ्जयोश्च मदुरायुधे पिरादरस्यामदवरुद्र प्रणीतो मानो महान्दमुदमानो अर्भकर्माणोक्षन्दमुदमान उक्षितम् मानो रेफिररम् मोदमादरम् प्रियमानस्तनवोरुद्रगेषः मानस्तोकेतन हेमानायुषिमानो गोषुमानो अश्वेदुरीर्षः वीरान्मानो रुद्रभामिरोधेहविष्मन्तो नमसा विधेमते आराते गोघ्नौतपोरुषघ्ने क्षयद्वीराय सुन्नमस्मेदे हस्तो रक्षाजनो हरिदरेव ब्रोह्यदाजनश्चरम यच्च द्विवराः स्वरस्वजङ्गर्दयुवानम् मृगम् न भीमपाहतमग्रम् मृडायरुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः रुद्रस्य दुर्मृणक्तमनुद्वेषस्य दुर्मतिरभायो अवस्थिरामगवद्भ्यस्तनश्वमेभ्यस्तोताय तनयाय विनया मेभृष्टमशवतमशिवो नः समनाभवा परमे वृक्षाय सन्निधाय कृत्यम् वदानाय विनागम् बिभ्रदागहे वेदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकम् हेतयोऽन्यमस्मन्निवपन्तुताः सहस्रान् सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः परादीनामुपागृहे सहस्राणि सहस्रभो ये रुद्रादिभोम्याम् एषाम् सहस्रयो जनेव धन्वानि तन्मसि अस्मिन्महत्यर्णमेन्दरिक्षे भवाधि नीलग्रीवाश्रीगण्ठाश्चरवाधाक्षमाचराः नीलग्रीवाश्रीगण्ठायुर्वो रुद्रा उपस्थिताः ये वृक्षेषु तस्मिन् जना नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिवासक्रवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु पिपतो जनान् ये पथाम्बधिरक्षयैलभिरायव्युधः ये तीर्थान् प्रकरन्ति शिवावन्तानुषङ्गिणः यहेतावन्तश्च भूयापुंसश्च रुद्राविदस्थिरे येषाम् सहस्रयो जने बधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यान्येऽन्तरिक्षे ये दिवेषामन्नम् वादो वर्षवृषवस्तेभ्यो दश प्रागेर्दशदक्षिणादश प्रतीतेर्दशोदीतेर्दशोर्ध्वास्तेभ्यो नमस्ते नामृयम् दुरेन्दुश्वायश्च नो द्वेष्टिरम् भोजम् भेदधामि कर्मकैयजामहे सुगन्धिम् पुष्टिवर्धनम् बन्धना नित्यामृत् रुद्र अग्नो यो अप्सुयोषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु एते सहस्रमयुरम् वाचामर्त्यो मत्याय हन्तवे यज्ञस्य मायया सर्वान् वयामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानाम् जन्मिरुद्रोपाविशान्तकः नपोर्भद्राय विष्णवे मृत्युर्मे पाहि सदा ॐ एकाच मे दुःसश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविपुंसदिश्च मे त्रयोविपुंसदिश्च मे पञ्चविपुंसदिश्च मे सप्तविपुंसदिश्च मे नवविपुंसदिश्च म एकत्रिपुंसच्च मे त्रयस्त्रिपुंसच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विपुंसदिश्च
मे चतुर्भिम चतिश्च मेष्टाभिम चतिश्च मे द्वात्रिभुम चच्च मे षट्रिभुम चच्च मे चत्वारिभुम चच्च मे चतुश्चत्वारिभुम चच्च मेष्टा चत्वारिभुम चच्च मे वाजश्च प्रसवश्च प्रियश्च चतुश्च सुवश्च मूर्धा च व्यश्नियश्चान्द्यायनश्चान्द्यश्च भुवनश्च भुवनश्चाधिपतिश्च बृहस्पति सोक्तवाच पृथिवीमा धर्मापाहिवंशे मधुमयिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमयिष्यामि मधुमतीन् देवेभ्यो वाचमुद्यानवं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा बन्धु शोभाय पितरो नु वदन्तु ॐ शान्ति शान्ति शान्तिः जातवेदसे सुनवामसोपमराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव शिन्दन्दरितात्यग्निः यामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचने कर्मफले सुजुष्टा दुर्गान् देवीकुम् शरणमहम् प्रपद्ये सुतरसितरसे नमः त्वम् पारयारभ्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वाश पृथिवी बहुलानुर्वे भवतोपायतनया यशय्योनिनो दुर्गहायातवेदस्यन्धन्नदा वा दुरितादिपर्षे अत्रिवन्मनसा गृणानो अस्माकम् मोद्यपिता तनूनाजितकम् सह मानदुग्रमग्निम् षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोषिकमेढ्यो अध्वरेषु सनाच्च होदानव्यश्च दत्से तनुवम् विप्रयस्वास्मभ्यम् च सौभगमायजस्वाभिर्जुष्टमयोक्तन्तरेन्द्रविष्णोरनु सञ्चरेम तस्य पृष्ठ सम्भसानो वैष्णवीम् लोकयमादयन्ताच्चायनाय विद्महे नयनमारुदेमहे तन्नो दुर्गे प्रचोदया तच्छञ्जोरावृणीमहे यज्ञपतये स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् छिन्ना अस्तद्विपदे शरदश्वदे ॐ शां दुःशां दुःशान्ते सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपाणम् विश्वतो वृत्त्वा अत्यतिष्ठद्दशाम् पुरुष एवेदकम् सर्वम् यद्भूतम् यच्च भूयोऽमृतत्वस्येषाणः इदन्नेनातिरोहति तावानस्य महिमा अनोज्यायागुश्च पुरुषः सविश्वाभूतानि त्रिपादस्यामृतम् दिवे पादोर्ध्वौ पुरुषः पादोऽस्येह भवात्पुरः विश्वम् व्यक्रामत शासनानशने अभे स्माद्भिराडजायत विराजो अधिपुरुषः जातोऽत्यश्चर पश्चाद्भूमिमथो पुनः पुरुषेण हविषा देवायज्ञमतन्वता सन्तोऽस्यासीदाज्यम् वेष्प इद्भश्चरद्भवेः सप्तास्या सम्बर्धयः सप्त सविधः कृता यद्यज्ञम् दम्भानाम् पुरजम् भजो यज्ञम् बर्हिष प्रोक्षम् पुरजम् जातवग्रतः येन देवाय दन्दाध्यार्दयश्च येज्ञात् सर्वभूतः सम्भृतम् व्रजदाज्योस्ताकुश्चक्रे वायव्यान् गाम्याश्च ये यज्ञात् सर्वभूतः सम्भृतः
आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भिवदनु यदास्ते धाता पुरस्ताद्यं याजहार शुक्रः प्रभुद्वान् प्रदिशश्च तस्वः एवं विद्वान् अमृत इह भवति अन्यः पन्था अजनाय विद्यते यज्ञेन यज्ञमय जन्तदेवाः धर्माणि प्रथमान्यासन्नाथनातं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः संभार पृथिव्यैरसा च विश्वकर्मणः समवर्तताधीस्य त्वष्टा विदध द्रूपमेति पुरुषश्च विश्ववाजानमग्रे दाहमेतं पुरुषं महान्तम् आदित्यवर्णं तपसः परस्तात् एवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिः सरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मनेजीनां पदमिच्छन्ति वेधसः यो देवेभ्यातपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नवार्जाय ब्राह्मये ऋतं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् एवं ब्राह्मणा विद्या देवा असन्वदे श्रीस्तदे लक्ष्मीश्च पत्न्यौ रात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् तं मनिषाण अमुं मनिषाण सर्वं मनिषाण तच्छञ्योरावृणे महे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं छिन्ना अस्तु द्विपदे शन्ततष्पदे ॐ शान्ति शान्ति शान्तिः हिरण्यवर्णां भरणें सुवर्णरजतस्रजां चन्द्रां भिरण्मयें लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मी बलप्रकामिनी यस्यां हिरण्यं विन्दे जङ्गामशम्भुरुजानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीम् श्रियं देवीमुपह्वये श्रीर्वा देवी दुषताम् कांसास्फुटां हिरण्यप्राकारा वार्द्राम् ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो बह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रीं देवजुष्टामुदाराम् तां पद्मनेमीं शरणमहं प्रपद्ये लक्ष्मी
मेनस्यतां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः अस्त्रफलानि तपसा नयन्द्रमायान्तरायाश्च बाह्या लक्ष्मीः उपेतुमां देवतः कीर्तिश्च वर्णातः प्रादुर्भूतास्मिराष्टेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुद्भिमासामराञ्ज्येष्ठामलक्ष्मीर्नाचयाम्यहम् अभूदवदवृद्धिं च सर्वाण्यमृतमे गृहात् गन्धद्वारां दुराचरुषां नित्यपुष्टां करिष्णीम् ईश्वरेकं सर्वभूतानां तामिह वह्वये श्रियम् मनसः काममाकोतिं वाचः सत्यपचेमहे पशूनां रूपमन्नस्य वयस्ये श्रेयतां यदः कर्तव्येन प्रजा भूतामयि सम्भवकर्तव श्रियं वासय मे कुले मातरं पद्ममालिनीम् न च देवीं मातरगुं श्रियं वासय मे कुले सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह काम आवह जातवेदो लक्ष्मीमनपगामिनी जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् यश्चिज प्रजता भोत्वा जोजादाज्जपन्वहम् श्रियः पञ्चदशञ्जस्थेकारं सततं जपेत महादेव्ये च विद्महे विष्णुपत्ये च धीमहे तन्नो लक्ष्मी प्रचोदयात् ॐ पृथिवी यस्ते मञ्जो विदद्वज्रसायकसः ओजः पुष्यति विश्वमानुषक साक्षामदार्समार्जन्तया सह सहस्कृतेन सह सह सहस्वदा मन्युरिन्द्र मन्युरेवास देवो मन्युरहोता वरुण जातवेदा मन्यं विजयेदते मानशेर्या पाशुनो मन्यो तपसा सजोषा अभी मन्यो तपसस्तवीयान् तपसा युजा विजहि शत्रो नो अमित्रः वृत्रः दस्युः च विश्वावशोऽन्यः त्वन्नः त्वं हि मन्यो अभिवो त्योजा स्वयम्भोर्भामो अभिमादिसाः विश्वचर्षनिःसहुरिस्सह वानस्मान्सो यः पृथना सुधेः अभागस्वन्नवपरे तोऽस्मितवक्रत्वा विषस्य प्रचेतः तन्त्वामन्यो वक्रतुर्जिहीराहं स्वाधनोर्बलदेयाजभेः अयं ते अस्प्युपमे शर्वां प्रदेचेन सहुरे स्वायः मन्यो वज्रन्नभिमामावृत्सहरा वदस्योन्नृतवोऽध्यापे अभिप्रेः दक्षिणतो भवा मेधा वृत्राणि जङ्घना बभूरे जोऽमिते धरणं बद्धो अग्रमुभा उपां समापि बाबा त्वया मन्यो सरधमारुजन्तो हर्षमाना मरुत्वः दिग्मेज आयुधा संसृजाना अभिप्रयं तु नरो अग्निरिवमन्यात्कृषितः सहस्रतेनानेर्णः सहुरे हूतये एधे हत्वाय शत्रोन् विभजस्वेद ओजो विमान सहस्रमन्यो अभिमाति वस्पे रुजन् वृणन् प्रवृणन् रेहि शत्रोन उग्रन्ते पायो नन्वारुद्धे शन्नयस एकजत्तो एको बहुनाभिसमन्यवेदितो विषो विषं युधजे अकृत्तरुत्तया युजा वयं जुवन्तं घोषो
जगृण्महे विजय चक्रदिन्द्र इवान बभ्रवो ओस्माकं मन्यो अधिपा भवेह प्रियन्ते राम सुहरे घृणीमसि विद्मा तमुत्सं बभूव आभोच्या सहजा वज्रसायक सहोऽभिभर्ष विभूतमुत्तरम् धनस्य पुरोहित संद्रजे संद्रष्टं धनमुभयोः समाकृतमस्पभ्यो दत्तां वर्णश्च मन्योः भियं दत्तां धन्वनागा धन्वना जिञ्जयेम धन्वना तीव्रा समदो जयेम धनश्चत्रोरपकामङ्कृणोति धन्वना सर्वाः प्रदिशो जयेम ॐ शान्ति शान्ति पृथिवी शान्ता साग्निना शान्ता सामे शान्ता शुचगं शमयत अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तगं शुचगं शमयत जौ शान्ता साधिच्येन शान्ता सामे शान्ता शुचगं शमयत पृथिवी शान्तिरन्तरिक्षगं शान्तिर्जौ शान्तिर्शान्तिरवान्तर दिशा शान्तिरग्निः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिर्यः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहकं शान्त्या सर्वशान्त्या पश्यन्ति पदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः सहना भवत सहनौ भुनक्त सह वीर्यं करवावहे तेजश्चिरावधेतमस्तु मा विद्विजावहे शान्ति शान्ति शान्तिः अग्निहोत्रात्मे हृदयाय नमः दर्शभो नमाचात्मे जलदे स्वाहा चातुर्मास्यात्मने जिगाये वशडो निरोढपटबन्धात्मने कवचाय हुम् ज्योतिष्ठमात्मने नेत्रत्रयाय भोषण सर्वकृत्वात्मने अस्त्राय भडो भूतभुवस्सुरो मदि दिग्विमोकः शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकं शुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे वामदेवाय नमः स्थानं समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः उपवेदं समर्पयामि रुद्राय नमः आभरणानि समर्पयामि कालाय नमः गन्धं समर्पयामि कलविकरणाय नमः चक्षुरानि समर्पयामि बलविकरणाय नमः बिल्वदलानि समर्पयामि त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारमेकबिल्लं शिवार्पणं त्रिशाखेभिल्लपत्रैश्च अच्छिद्रैः कोबलेश्वभैः तव पूजां करिष्यामि एकबिल्लं शिवार्पणं दन्तश्वकोटिदानानि अश्वमेधशतानि च कोटिकन्यामहादानम् एकबिल्लं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनम् प्रयागे बाधवं दृष्ट्वा एकबिल्लं शिवार्पणं तुलसी बिल्व निर्गुण्डे जम्बीरामरकं तथा पञ्चबिल्व विदिख्यातमेकबिल्लं शिवार्पणम् एकैकबिल्वपत्रेण कोटियज्ञफलं भेद् महादेवस्य पूजार्थमेकबिल्लं शिवार्पणम् शिवाय नमः महेश्वराय नमः शम्भवे नमः पिनाकिने नमः शशिशेखराय नमः वामदेवाय नमः विरूपाक्षाय नमः कवर्दिने नमः नीललोहिताय नमः शङ्कराय नमः शूलबाणये नमः खट्वाङ्गने नमः विष्णुवल्लभाय नमः शुभविष्टाय नमः अम्बिकानाथाय नमः श्रीगन्धाय नमः भक्तवत्सलाय नमः भवाय नमः शर्वाय नमः त्रिलोकेशाय नमः श्रीगन्धाय नमः शिवाप्रियाय नमः उग्राय नमः कपालने नमः कामारये नमः अन्धकासरसूदनाय नमः गङ्गाधराय नमः ललाटाक्षाय नमः कालकालाय नमः कृपानिधये नमः भीमाय नमः परजहस्ताय नमः मृगपाणये नमः जटाधराय नमः कैलासवाचने नमः कवचने नमः
कठोराय नमः त्रिपुरांतकाय नमः वृषांगाय नमः वृषभारूढाय नमः भस्माद्धोरज विग्रहाय नमः सामप्रियाय नमः सर्वमयाय नमः त्रयेमूर्तये नमः अनीश्वराय नमः सर्वज्ञाय नमः सर्वंगाय नमः परमात्मने नमः सोमसूर्याग्निलोचनाय नमः हविषे नमः यज्ञमयाय नमः सोमाय नमः पंचवक्त्राय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः वरनाथाय नमः प्रजापतये नमः हिरण्यकेतुसे नमः दुर्धर्षाय नमः गिरीशाय नमः गिरीशाय नमः अनघाय नमः भुजंगभूषणाय नमः भर्गाय नमः गिरिधन्वने नमः गिरिप्रियाय नमः कृत्तिवासिने नमः पुराराधये नमः भगवते नमः प्रमथाधिपाय नमः मृत्युंजयाय नमः सूक्ष्मतनवे नमः जगद्व्यापने नमः जगद्गुरवे नमः व्योमकेशाय नमः महासेनजनकाय नमः चारविक्रमाय नमः रुद्राय नमः भूतपतवे नमः स्थानवे नमः अहिर्बुद्ध्याय नमः दिगंबराय नमः अष्टमूर्तये नमः अनेकात्मने नमः सात्विकाय नमः शुद्धविग्रहाय नमः शाश्वताय नमः खंडवर्षवे नमः अजाय नमः पाशविमोचकाय नमः मृडाय नमः पशुपतये नमः देवाय नमः महादेवाय नमः दक्षाधाराय नमः अव्यग्राय नमः सहस्राक्षाय नमः सहस्रपादे नमः अपवर्गप्रदाय नमः अनन्ताय नमः तारकाय नमः परमेश्वराय नमः नानाविधपरिमलपत्रपुष्पाक्षदान् समर्पयामि धूपं वनस्पत्यद्भवेर्दिव्ये नानागन्धैः सुसंयुतः आघ्रेय सर्वदेवानां धूपमाघ्रापयामि उद्देप्यस्य जातवेदोपघ्नन्यररतिं मम पशोगश्च वक्षमावह जीवनं च दिशोदिशः साक्षाद्दीपं दर्शयामि धूपदीपान्ते शुद्ध आत्मनेयं समर्पयामि नैवेद्यं निवेदयामि दीपं दर्शयामि दीपं उद्देप्यस्य जातवेदो साक्षाद्दीपं दर्शयामि धूपदीपान्ते शुद्ध आचमनीयं समर्पयामि नैवेद्यं निवेदयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ध्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा मध्ये मध्ये उदक पानीयं समर्पयामि अमृताविधारमसे उत्तरापोषं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्ध आचमनीयं समर्पयामि पूगे फलैश्च कर्पूरैः नागवल्लीधरेऽर्जितम् मुक्ताचोन्नतमायुक्तम् ताम्बूलम् प्रतिगृक्षिताम् ताम्बूलदयितु दक्षिणाम् समर्पयामि तथा नीराजनो కదిలె ప్రాణుల్లోన నీవే కదలని స్థాణువనగ నీవే సదయాలింగమయుడ నీవే అణువణువులోన నీవే జగమున అంతట నీవే శివ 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 శంభో శివ సాంబ శివ గుణు మంగళం స్వామి అభివందనం శివ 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 శంభో శివ సాంబ శివ గుణము మంగళం స్వామి అభివందనం వెండి కొండ పైన వెలుగు వేడా చెండికమ్మ వల చిన్న మొనగాడ వెండి కొండ పైన వెలుగు వేడా చెండికమ్మ వల చిన్న మొనగాడ
దండి మహిమలు గలవాడ నిండు మూచులు ఎత్తి నీడ దండము శంభుదేవుడ శివ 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 శంభో శివ సాంబ శివ గుణము మంగళం స్వామి అభివందనం రామలింగగిరి మందిర దిక్పట ప్రేమ విశ్వనాథునేలవకట రామలింగగిరి మందిర దిక్పట ప్రేమ విశ్వనాథునేలవకట రామ రామ జట జట రావయ్య జట మకుట రామ రామ జట జట రావయ్య జట మకుట నామది కొనుము బాసట నామది కొనుము బాసట శివ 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 శంభో శివ సాంబ శివ గొనుము మంగళం స్వామి అభివందనం స్వామి అభివందనం మంగళం గిరిజాంబికా సంగ కరుణాంతరంగ మదన మదహర సాంబ శివలింగ మంగళం గిరిజాంబికా సంగ కరుణాంతరంగ మదన మదహర సాంబ శివలింగ మంగళాంగ సుశుంగ వృషభతు రంగజిత మాతంగ మాతరంగ సంగర రంగ నిర్జతి నిర్జనుజ భవభయ భంగ ద్రుత గంగా తరంగ మంగళము గిరిజాంబికా సంగ కరుణాంతరంగ మదన మదహర సాంబ శివలింగ నీలలోహిత భస్మమయ పాల హరకాల కాల పాలలోచన కలిత పణిజాల నీలలోహిత భస్మమయ పాల హరకాల కాల పాలలోచన కలిత పణిజాల పాలిత అఖిల లలిత లేత లోల సద్గుణ జాల కలతల పాలిత అఖిల లలిత లలిత లోల సద్గుణ జాల కలత షోడశ పరిపాల దేవ దయాళవాళ సుశీల జయ జయ మంగళం గిరిజాంబికా సంగ కరుణాంతరంగ మదన హర హర సాంబ శివలింగ చండికా ప్రియ చండ భుజ దండ రాకేందు మండల మండితాంత్రిక వీర ధృత రుండ చండికా ప్రియ దండ భుజ దండ రాకేందు మండల మండితాభ్ర కిరీట ధృత రుండ దండలిండి మద మరుణాదమ జాండవు నిండ నిండగా దండ నిండి మద మరుణాగమ గాంధ భాండము నిండ నిండుగా చందర శంఖము మృగన కంద దాండవ లీన సల్పు మంగళము గిరిజాంబికా సంగ కరుణాంతరంగ మదన మదహర సాంబ శివలింగ యక్షరక్షిత కక్షసిత పక్ష దక్షాధరక్షక ఊక్ష దుష్ట విపక్ష నిటలాక్ష యక్షరక్షిత రక్షసిత పక్ష దక్షాధరక్ష రక్షర రూక్ష దుష్ట విపక్ష నిటలాక్ష దక్ష రాక్షస శిక్ష దక్షణ మోక్షద విరూపాక్ష సుందర దక్ష రాక్షస శిక్ష దక్షణ మోక్షద విరూపాక్ష సుందర వక్ష ధృత రుద్రాక్ష దేవధ్యక్ష విషభ క్షణ క్షమ శుభ మంగళం గిరిజాంబికా సంగ కరుణాంతరంగ మదన మదహర సాంబ శివలింగ మల్లికార్జున శర్వ సర్వేశ కైలాసవాస మహిత వైభవ పాప చయనాశ మల్లికార్జున శర్వ సర్వేశ కైలాసవాస మహిత వైభవ పాప చయనాశ ఎల్ల వేళల యుళ్ళమున విలసిల్లి భక్తుల ప్రేమ పూజల ఎల్ల వేళల యుళ్ళమున విలసిల్లి భక్తుల ప్రేమ
పూజల చల్లగా గురుమయ్య మది రంగిల్లగా విశ్వేతమృత శివ మంగళం గిరిజాంబికా సంగ కరుణాంతరంగ మదన మదహర సాంబ శివలింగ మదన మదహర సాంబ శివలింగ रारा मंगल मंदु को राहरा न भारम मुनि वे भवानी वरा रारा मंगल मंदु को राहरा न भारम मुनि वे भवानी वरा न भारम मुनि वे भवानी वरा కనులారనిను జూడ మనసున్నది కనులారనిను జూడ మనసున్నది జీవనమేమో పరికింప క్షణమైనది కనులారనిను జూడ మనసున్నది జీవనమేమో పరికింప క్షణమైనది కనవేమయ్యా ఓ కరుణామయ్యా ఓ కరుణామయ్యా నీ కనికారమునగా నీ మనలేమయ్యా హర రారా పశుపతి రారా పురవర రారా మంగళమందు కోరా హరా నా భారం మునిదే భవానీవరా ఎడబాసి గడియైన విడనాడకు నన్నెడబాసి గడియైన విడనాడకు నీ అడిలో నన్నిడు కొమ్ము పడనీయకు ఎడబాసి గడియైన విడనాడకు నీ అడిలో నన్నిడు కొమ్ము పడనీయకు తడవెందుకు కన్నడ సేయకు కన్నడ సేయకు నీ అడుగంటి పడియుండు జడిపించకు నీ అడుగంటి పడియుండు జడిపించకు హర రారా పురవర రారా శంభోరారా మంగళమందు కోరాహరా నా భారం నీదే భవానీవరా పరమాత్మ విశ్వేశ వరదా శివా పరమాత్మ విశ్వేశ వరదా శివా భాసుర పాండురంగాశ్రమాశ్రీకర భాసుర పాండురంగాశ్రమాశ్రీకర పరమేశ్వరా ఓ గిరిజా ప్రియా పరమేశ్వరా ఓ గిరిజా ప్రియా శంకర దీన మందార శశిశేఖర శంకర దీన మందార శశిశేఖర హర రారా పశుపతి రారా హర హర రారా శంభో రారా మంగళ మందు కోరా హరా నా భారం మునిదే భవానీ వర నా భారం మునిదే భవానీ వర నా భారం మునిదే భవానీ వర మంగళమోలలితా అనురాగ హృదాన్విత సత్కలితా మంగళమోలలితా అనురాగ హృదాన్విత సత్కలితా మంగళమోలలితా ధనజుల నడగా చెడి విక్రమము ఘనమౌయనలేని పరాక్రమము ధనజుల నడగా చెడి విక్రమము ఘనమౌయనలేని పరాక్రమము ధ్వనియై ఘనమై ధ్వనియై ఘనమై గను నిజము ధ్యానానికి నీవే సదా నిలయం మంగళమో లలిత అనురాగ హృదాన్విత సత్కలిత మంగళమో లలిత
శరదిందిరని ముఖ చంద్రికలు విరబూసిన మల్లెల మాలికలు శరదిందిరని ముఖ చంద్రికలు విరబూసిన మల్లెల మాలికలు శరణం తవ చరణం శరణం తవ చరణం సచరాచర కోటికి ఆభరణం మంగళమోలలిత అనురాగ హృదాన్విత సత్కలిత మంగళమోలలిత శ్రుతుల రయగనీరని రూపం స్తుతి జేయుటకు హాతీతం శ్రుతుల రయగనీరని రూపం స్తుతి జేయుటకు హాతీతం మదిలో వెతలేగద శాపం నా కృతికి సన్నిలయం సదయం మంగళమో లలిత అనురాగ హృదాన్విత సత్కలిత మంగళమో లలిత శ్రీయకాంతాయ కళ్యాణ నిధే నిధయేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం మంగళం కోసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనోజాయ సార్వభౌమాయ మంగళం శ్రీపుర నివాసాయ కామితార్థ ప్రదాయనే విశాలాక్షి సమేతాయ విశ్వనాథాయ మంగళం వీరాజనం గృహాణేదం పంచవర్తి సమన్వితం తేజోరాశమయం దత్తం గృహాణ పరమేశ్వర నిత్యశ్రీరస్తు నిత్యమంగళాని భవంతు సంతతం శ్రీరస్తు సమస్త సన్మంగళాని భవంతు నమః పార్వతీపదే హర హర మహాదేవ హర ఓం ధాతాపురస్తాజముదాజహార చక్ర ప్రవిద్వాన్ ప్రతిశశతస్రః ఏవం విద్వానమృతైః భవతి నాన్యః పంథాయనాయ విద్యతే సహస్రశీరుషం దేవం విశ్వాక్షం విశ్వశంభువం విశ్వనారాయణం దేవమక్షరం పరమం పదం విశ్వతః పరమాన్ నిత్యం విశ్వం నారాయణ గుంహరిం విశ్వమేవేదం పురుషస్తద్విశ్వమపజీవతే విశ్వస్యాత్మేశ్వరగుం శాశ్వత శివవచ్చుదం నారాయణం మహాజ్ఞేయం విశ్వాత్మానం పరాయణం నారాయణ పరో జ్యోతిరాత్మా నారాయణ పరః నారాయణ పరం బ్రహ్మతత్వం నారాయణ పరః నారాయణ పరో ధ్యాతాధ్యానం నారాయణ పరః జగత్ సర్వం దృశ్యతే శ్రూయతే అంతర్బహిస్త తత్ సర్వం వ్యాప్య నారాయణ స్థితః అనంతమవ్యయం కవిగుం సముద్రే విశ్వశంభవం పద్మకోశ ప్రదీకాశకం హృదయం చాప్యదోముఖం అభోమిష్ట్యావిరస్యాం తేనాభ్యాముపరితిష్ఠతే కాలమాలాకులం భాతి విశ్వస్యాయతనం హరిః సంతతకం శిలాభిస్త్వలం భచ్చాకోశ సన్నిభం శాంతే సుసురకం సూక్ష్మం తస్మిన్ సర్వం ప్రతిష్ఠితం తస్య మధ్యే మహానగ్నిర్విశ్వాచ్యర్విశ్వతోముఖః సాగ్రభగ్వ్యభజం తిష్ఠన్నాహార ేరస్మయస్తస్య సంతతాపయతి స్వందేహమాపాదతలపస్తగః తస్య మధ్యే మహానకాశీలతో యుధమధ్యస్తాద్విజ్జుల్లేఖేవ భాస్వరా జీవాశోకవత్తన్వే పీతాభాస్వస్త్యనోపమా శిఖాయా మధ్యే పరమా ఆత్మా వ్యవస్థితః స బ్రహ్మ స శివ స హరిశ్చ రసోక్షర పరమస్వర ఆం తద్బ్రహ్మా ఓం తద్వాయుః ఆం తదాత్మా ఓం సత్యం ఆం తత్సర్వం ఓం తత్పురోం నమః అంతశ్చరతి భూతేషు గుహాయాం విశ్వమూర్తిషు త్వం యజ్ఞస్వం వషట్కారస్త్వమింద్రస్వగుం రుద్రస్త్వం విష్ణుస్త్వం బ్రహ్మత్వం ప్రజాపతిః తదాప ఆపోజ్యోతిరసోమృతం బ్రహ్మపూర్భువస్సు వరో రాజాధిరాజాయ ప్రసంయసాహినే
वयम् वै श्रवणाय कुर्मः समे कामान् काम कामाय वक्यम् रामेश्वरो वै श्रवणो ददातु उभेराय वै श्रवणाय महाराजाय नमः ॐ स्वस्ति साम्राज्यम् भोज्यम् स्वराज्यम् राज्यम् पारमेष्ठ्यम् राज्यम् महाराज्यमाधिपत्यमयम् आनन्दपर्यायैष्या सार्वभौमः सार्वायुषः धाता परार्धात्समुद्रपर्यन्ताय एकराणिरे तदप्येष श्लोकोऽभिगीतमरुतः परिवेष्टारो मरुतस्यावसङ्गृहे आविभिक्षितस्य कामप्रिय विश्वे एतं विष्णवे चरुं निर्वपति यज्ञावैष्णवः यज्ञ एवं ततः प्रतिष्ठते स्वात्रयः विष्णवे स्वाहा यज्ञाय स्वाहा स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नाविष्ट प्रचोदयात् देव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्ना लक्ष्मी प्रचोदयात् परुषाय विद्महे महादेवाय धीमहि तन्ना रुद्र प्रचोदयात् आत्यायनाय विद्महे कन्याकुमारि धीमहि तन्ना दुर्गे प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नो वाणी प्रचोदयात् पुरुषाय विद्महे वक्रतुण्डाय धीमहि प्रचोदयात् पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दि प्रचोदयात् पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् हंसाय विद्महे परमहंसाय धीमहि हंसः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणो जगद्ब्रह्मा शिवो मे अस्तु सदाशिवो वेदादौ स्वर प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः पूर्णाविशालाख्ये समेत विश्वेश्वरादित्रयस्त्रिंशत्कोटिदेवताभ्यो नमः पादारविन्दयोः मन्त्रपुष्पाञ्जलिं समर्पयामि प्रदक्षिणं यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणे पापोऽहं पापकर्माहं पापात्मा पापसम्भवः मां कृपया देव शरणागतवत्सलान्यथा शरणं नास्ति त्वमेव शरणं मम कारुण्यभावेन रक्ष रक्ष परमेश्वर आत्मप्रदक्षिणत्रय नमस्कारान् समर्पयामि पुनः पूजां करिष्ये छत्रमाच्छादयामि चामराभ्यामि ययामि चन्दनयामि श्रावयामि अङ्गोदिकानारोहयामि श्वानारोहयामि ज्ञानारोहयामि समस्तरायोपचारशक्योपचार पूजां समर्पयामि यस्य स्मृत्या च रामोख्यनवम् अर्कवशोन्दोर्पयामि सर्वादेव सर्वाय देवाय नमः चम्पकवशं समर्पयामि ईशानाय देवाय नमः पुण्णागवशं समर्पयामि पशुपते देवाय नमः नन्द्यावृतवशं समर्पयामि रुद्रा देवाय नमः पादवशं समर्पयामि उग्राय देवाय नमः बृहदेवशं समर्पयामि भीमाय देवाय नमः करवेरवशं समर्पयामि महतो देवाय नमः द्रोणवशं समर्पयामि भवस्य देवसपत्ने नमः अर्कवशं समर्पयामि शर्वस्य देवसपत्ने नमः चम्पकवशं समर्पयामि ईशानस्य देवसपत्ने नमः पुण्णागवशं समर्पयामि पशुपते देवसपत्ने नमः नन्द्यावर्तवशं समर्पयामि रुद्रस्य देवसपत्ने नमः पाडलवशं समर्पयामि उग्रस्य देवसपत्ने नमः बृहदेवशं समर्पयामि भीमस्य देवसपत्ने नमः करवेरवशं समर्पयामि महतो देवसपत्ने नमः द्रोणवशं समर्पयामि भवन् देवं तर्पयामि शर्वं देवं तर्पयामि ईशानं देवं तर्पयामि पशुपतिं देवं तर्पयामि रुद्रं देवं तर्पयामि
तर्पयामे, उग्रं देवं तर्पयामे, भीमं देवं तर्पयामे, महांतं देवं तर्पयामे, भवस्य देवसुभद्रं तर्पयामे, शर्वस्य देवसुभद्रं तर्पयामे, ईशानस्य देवसुभद्रं तर्पयामे, प्रभुदेव देवसुभद्रं तर्पयामे, रुद्रस्य देवसुभद्रं तर्पयामे, उग्रस्य देवसुभद्रं तर्पयामे, भीमस्य देवसुभद्रं तर्पयामे, महतो देवसुभद्रं तर्पयामे, तर्पयित्वा तत्पुरुषाय महादेवादेमहे तन्नार्थ प्रचोदयात् अघोरेभ्यो अघोरेभ्यो घोर घोरतरेभ्य सर्वेभ्य सर्व सर्वेभ्योर्मस्ते रुद्रोपेभ्य यथाशक्तिरुद्रगायत्री जप्त्वा यस्य स्मृत्यादि नामोक्त्यादौ पूजा क्रियादिषु न्यूनं सम्पूर्णतां यात् सज्जावन्धेतमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरा यत्पोयितुम् यादेव परिपूर्णं तस्मे अनेना यथाशक्ति यथा ज्ञानेन कृते ज्ञानेन कृता गंगापुरमहोत्सवा एकादशी वसे कृता प्रातः काल पूजन भगवान सर्वात्मकः सर्वं श्री त्रयस्त्रिंशत् कोटि देवता समेता श्री काशी विश्वनाथ समेत श्री ब्रह्मेन्द्र स्वामी देवता चरणारविंदा अर्पणमस्तु लोकास्तवस्ताः सुखिना भवन्तु काले वर्षित पर्जन्य पृथ्वी सशिशालिनी येषो यम क्षोभरहितो ब्राह्मणा सन्तु निर्भयाः अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधर्मा सधर्मा सन्तु जीवन्तु शरदां शरौ प्रार्थनम् रत्नैकल्पितमासनम् हिमजलैः स्नानम् च दिव्याम्बरम् नानारत्नविभूषितम् मृगपदामोदाङ्कितम् चन्दनम् जादीचम्पकबिल्वपत्रवजितम् पुष्पम् च रूपम् तथा दीपम् देवजलानिधे पशुपते हृत्कल्पितम् दृश्यताम् सवर्णेन रत्नखण्डखजिते पात्रे घृतम् आयसम् भक्ष्यम् पञ्चविदम् वयोदधीतम् रम्भाफलम् पानकम् शाखानामयुतम् जलम् रुचिकरम् कर्पूरखण्डोज्ज्वलम् ताम्बूलम् मनसामया विरचितम् भक्त्वा प्रभो श्रीगुरु छत्रम् चामरयोर्युगम् यजनकम् तादर्शकम् निर्मलम् वीणाभेरुदङ्गकाहलकला गीतम् च नृत्यम् तथा साष्टाङ्गम् प्रणतस्तुतिर्बहुविधा हेतत् समस्तम् मया सङ्कल्पेन समर्पितम् पूजागृहाण प्रभो आत्मार्थम् गिरिजाबलिसहचराः प्राणाश्चरीरम् गृहम् पूजाते विजयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधि स्तोत्राणि सर्वागिनः यद्यत् कर्म करोमि तत्तदखिलम् शम्भोतमाराधनो करचकरचकृतम् वा श्रवणनयनम् वा मासम् वाराधम् विहितमहितम् वा सर्वेतक्षम स्वा शिव शिव करुणाभ्ये श्री महादेव शम्भो शिव शिव करुणाभ्ये महादेव शम्भो नमः पार्वती महादेव शम्भो आशावशादष्ट दिगन्तराले देशान्तरभ्रान्तमशान्तबुद्धिम् आकारमात्रादवनीसुरम्बाम् अकृत्यकृत्यम् शिव पाहि शम्भो संसा मांसास्ति मज्जा मलमूत्रपात्रगात्राभिमानोञ्झितकृत्यजालम् मद्भावनम् मन्मदपीडिताङ्गम् मायामयम् माम् शिव पाहि शम्भो इष्टानृतम् भ्रष्टमनिष्टधर्मम् नष्टात्मबोधम् नयनेशहीनम् कष्टारुषड्वर्गनिपीडिताङ्गम् दुष्टोत्तमम् माम् शिव स्वाहि शम्भो वेदागमाभ्यासरसानभिज्ञम् पादारविन्दम् तवनार्चयन्तम् वेदोक्तकर्माणि विलोपयन्तम् वेदाकृते माम् शिव पाहि शम्भो अन्याय्य वित्तार्जनसक्तचित्तम् अन्यासु नारीश्वनुरागवन्तम् अन्यान्न भोक्तारमशुद्धदेहम् आचारहीनम् शिव पाहि शम्भो पुरात्ततापत्रयतप्तदेहम् पराङ्गतिम् गन्तुमुपायवर्ज्यम् परावमानैकपरात्मभावम् नराधमम् माम् शिव पाहि शम्भो पिता यथा रक्षति पुत्रमीश जगत्पिता त्वम् जगतः सहायः कृतापराधम् तव सर्वकार्ये कृपानिधे माम् शिव पाहि शम्भो हर हर शम्भो हर
हर हर शंभो हर हर शंभो गिरिजा बंधो शिव शिव शंकर शंकर भूतपते भूतपते शिव गिरीश महापत गिरीश महापत जलधेरस्मा उद्धर दीना उद्धर दीना उपाजलधे हर हर शंभो शंभो हर हर शंभो हर हर शंभो गिरिजा बंधो शिव शंकर शिव शंकर भूतपते भूतपते गिरीश महापते गिरीश महापते जलधेरस्मा उद्धर दीना उद्धर दीना उपाजलधे उपाजलधे धर्मस्य विजयोस्तु धर्मस्य येयोस्तु धर्मस्य आशोस्तु धर्मस्य आशोस्तु आनिशो सद्भावनास्तु सद्भावनास्तु विश्वस्य कल्याणमस्तु विश्वस्य कल्याणमस्तु लोहस्य निवारणमस्तु हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण भवानी प्रतिदेह गेहम साक्षी शिव सर्वगतोऽन्तरात्मा साकाश